costume. They were fun. पूर्वं रामतपोवनाभिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं। पूर्वं रामतपोवनाभिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणम्। वालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। हे बालाः, कथं सन्ति? रामायणस्य कथां श्रोतुं सिद्धाः वा? रामायणस्य चतुर्थे भागे वयं दशरथः शापग्रस्तः कथं जातः इति दृष्टवन्तः खलु? तर्हि आगच्छन्तु, अद्य वयं दशरथमहाराजस्य पुत्रोत्पत्तिः कथं जाता इति पश्यामः। तथैव बालरामस्य बाललीलामपि पश्यामः, अस्तु वा? श्रवणकुमारस्य पितुः सकाशात् शापं प्राप्य दशरथमहाराजः प्रासादं प्रति आगच्छति। तत्र आगत्य स्वसभायां वने किं किं प्रवृत्तम् इति सर्वं सूचयति। तदा इक्ष्वाकुवंशस्य कुलगुरुः वसिष्ठः पुत्रवियोगेन मरणं प्राप्नोतु इति यः शापः श्रवणकुमारस्य पित्रा दत्तः, सः भवतः अपि पुत्रोत्पत्तिः भविष्यति इत्यस्य सङ्केतः एव। अतः चिन्तां मा करोतु, पुत्रकामेष्टियागं करोतु, अवश्यं पुत्रोत्पत्तिः भविष्यति इति उपदिशति। महर्षि वसिष्ठस्य वचनानुसारं दशरथमहाराजः विभाण्डकमुनेः पुत्रस्य ऋष्यशृङ्गस्य आधिपत्ये सन्तानप्राप्त्यर्थं पुत्रकामेष्टियागं करोति। यज्ञसमये यज्ञकुण्डस्य मध्यभागात् प्राजापत्यपुरुषः प्रत्यक्षः भवति। सः दशरथमहाराजाय एकं पायसेन पूरितं पात्रं ददाति। वदति च, एतत् पायसं सर्वेभ्यः पत्नीभ्यः ददातु इति। तदा दशरथमहाराजः पात्रे विद्यमानस्य पायसस्य अर्धांशं प्रथमपत्न्यै कौसल्यायै ददाति, अपरम् अर्धांशं प्रियपत्न्यै कैकेय्यै ददाति। अनन्तरं तयोः भागे पुनः एकैक अर्धांशं सुमित्रायै यच्छन्तु इति वदति। दशरथमहाराजस्य आदेशानुसारं कौसल्या कैकेयी च स्वीयभागे अर्धांशं सुमित्रायै यच्छतः। तिस्रः अपि पत्न्यः स्वीयभागत्वेन प्राप्तं पायसं भुक्तवत्यः। इत्थं केभ्यश्चित् दिनेभ्यः अनन्तरं तिस्रः अपि पत्न्यः गर्भवत्यः जाताः। अग्रे किं जातं जानन्ति वा? चैत्रमासस्य नवम्यां तिथौ मध्याह्ने कौसल्यायाः गर्भात् दशरथस्य प्रथमपुत्रस्य जननं जातम्। कैकेय्याः गर्भात् द्वितीयपुत्रस्य जननं जातम्। तथैव सुमित्रायाः गर्भात् युगलस्य जननं जातम्। पुत्रोत्पत्त्या
दशरथमहाराजः बहु हर्षमनुभवति। तथैव अयोध्यायाः सर्वे प्रजाः बहु हर्षमनुभवन्ति। दशरथमहाराजः सर्वेभ्यः प्रजाभ्यः दानधर्मादिकार्यं करोति। ततः परम् एकादशे अहनि दशरथमहाराजः महर्षिवसिष्ठं स्वपुत्रेभ्यः नामकरणसंस्कारं कर्तुम् आह्वयति। तस्मिन् शुभावसरे महर्षिवसिष्ठः दशरथमहाराजस्य प्रथमपुत्रस्य रामः इति नामकरणं करोति। कैकेय्याः पुत्रस्य भरतः इति, तथैव सुमित्रायाः ज्येष्ठपुत्रस्य लक्ष्मणः इति, कनिष्ठपुत्रस्य च शत्रुघ्नः इति नामकरणं करोति। एवमेव चतुर्णामपि पुत्राणां बाल्यं बहु आनन्ददायकम् आसीत्। तेषां चेष्टां दृष्ट्वा दशरथमहाराजः तिस्रः अपि पत्न्यः आनन्देन कालयापनं कुर्वन्ति स्म। तर्हि बालाः ज्ञातवन्तः खलु दशरथः कथं पुत्रकामेष्टियागेन पुत्रोत्पत्तिं प्राप्तवान् इति। रामस्य चेष्टाः तु अद्वितीयाः चमत्कारयुताः च आसन्। तस्य बाल्यलीला कथाम् एकां श्रावयामि वा? पश्यन्तु तर्हि। एकस्मिन् दिने कौसल्या बालरामं स्नापयित्वा अलङ्कारं च कृत्वा शय्यायां शायितवती। स्वयमपि स्नानादिकं समाप्य शङ्करस्य पूजां कर्तुम् आरब्धवती। ततः परं शङ्कराय लड्डुकस्य नैवेद्यं समर्प्य अन्यत्र किञ्चित् कार्यार्थं गतवती। किञ्चित् कालात् परं किं जातं, पुनः पूजागृहमागत्य पश्यति, तत्र बालरामः शङ्कराय समर्पितं लड्डुकम् आनन्देन खादन्नासीत्। एतद् दृष्ट्वा कौसल्या, अरे मम प्रियपुत्र राम, भवान् तु शयानः आसीत् खलु, अत्र कदा आगतवान्? एतत् किं कुर्वन् अस्ति भवान्? भगवतः नैवेद्यं खादन् अस्ति वा? इति आश्चर्येण पृच्छति। तदा रामः, एव मातः, पश्यतु, मम हस्ते लड्डुकमेव नास्ति, एकमेव खादितवान् इति वदति। कौसल्या बहु-आश्चर्येण झटिति स्वान्तःपुरं गत्वा रामस्य शय्यां परिशीलयति। तत्र रामः अस्ति वा इति। रामः निद्रातः उत्थाय आनन्देन तत्रैव क्रीडन् आसीत्। अरे पुत्र, अत्रापि भवान् अस्ति। किं करोति भवान्? अत्र पूजागृहे अपि भवान् लड्डुकं खादन् अस्ति, अत्र शय्यायां क्रीडन् अपि अस्ति। अरे एतत् किं जातं? महदाश्चर्यमिदम् इति पृच्छति। मातः, अहं तु क्रीडन् अस्मि इति रामः आनन्देन वदति। अत्र पूजागृहेऽपि रामः लड्डुकं खादन् अस्ति, तत्र शय्यायामपि क्रीडन् अस्ति। महदाश्चर्यमिदम्। इत्थं वदन्ती कौसल्या राममुत्थाप्य क्षीरं पाययति आनन्देन। दृष्टवन्तः खलु बालाः? एवमेव पश्यन्तु अग्रेपि किं करोति रामः इति। स्व अनुजैः सह रामः आनन्देन क्रीडति स्म। एकवारं क्रीडनवेलायां पिता दशरथः, हे राम, आगच्छतु अत्र इति मृत्तिकया क्रीडन्तं रामम् आहूतवान्। किन्तु पितुः शब्दं श्रुत्वापि मृत्तिकया एव सः क्रीडन् आसीत्। माता कौसल्या यदि तम् आह्वातुं गच्छति तर्हि, मातः, भवती मां गृहीतुं न शक्नोति, अहं तु धावामि
इति वदन् मातुः सकाशात् आत्मानं गोपयित्वा तिष्ठति स्म अथवा धावति स्म अपि। मृत्तिकया क्रीडित्वा पितुः अङ्के गत्वा उपविश्य हसति स्म। तदा दशरथः अरे पुत्र, अधुना पितुः अङ्के आगतवान् भवान्? इति वस्त्रं मलिनं जातं चेदपि किञ्चिदपि खिन्नः न भूत्वा हर्षेण तं प्रीणाति स्म। इत्थं बालरामः बहुविधं बाल्यलीलां प्रदर्शयन् आसीत्। तथैव बाल्यादारभ्य लक्ष्मणः रामेण सह आधिक्येन तिष्ठति स्म। शत्रुघ्नः च भरतेन सह क्रीडन् आधिक्येन तिष्ठति स्म। इत्थं चत्वारः अपि पुत्राः आनन्देन भवन्ति स्म। तद्दृष्ट्वा तिस्रः अपि मातरः बहु हर्षमनुभवन्ति स्म। हे बालाः, दृष्टवन्तः खलु रामस्य बाल्यलीलां चेष्टां च? तर्हि रामायणस्य अग्रिमे भागे वयं रामः ताडकायाः संहारं कथं कृतवान् इति पश्यामः। अस्तु वा? धन्यवादः। Angela Star.